संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम्। क्षम्यतां, मध्ये एकः श्लोकः विस्मृतः। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरं संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरं वन्दे संस्कृतमातरम्। सर्वेभ्यः शुभसायम्। इदानीं गीताप्रवेशस्य 15 पाठः समाप्तः अस्माकं। 16 पाठः अस्ति भाषणपरिपाटी। तत्र कृत्प्रत्ययान् अधिकृत्य वयं पठामः। ह्यः कक्षासमाप्तिसमये अहम् उक्तवान्, संस्कृते प्रत्ययाः बहुविधाः सन्ति। तेषु धातुभ्यः ये प्रत्ययाः भवन्ति विभिन्नेषु अर्थेषु, अर्थाः बहवः सन्ति। तत्र ते प्रत्ययाः कृत्प्रत्ययाः इति भवन्ति। यथा असमापकक्रिया इति तेलुगुभाषायां वदामः। एकं कार्यं कृत्वा द्वितीयकार्यं यदा करोति तदा क्त्वा इति प्रत्ययः भवति। एवमेव यदि धातुः उपसर्गसहितः अस्ति, एकं कार्यं कृत्वा द्वितीयं कार्यं करोति तदा क्त्वा स्थाने ल्यप् भवति। यथा ग्रन्थालयं गत्वा पुस्तकं पठामि इति वाक्यम्। अहम् उपविश्य वाक्यं पुस्तकं पठामि इति। अहम् उपविश्य ग्रन्थं पठामि। अत्र उपविश्य इत्यत्र उप इति उपसर्गः अस्ति, अतः उपविश्य इति ल्यप् प्रत्ययः भवति। इति एकः प्रत्ययः, क्त्वा ल्यप्। एवमेव तुमुन्, क्तवतु, क्ता, शत्रु, शानच्, एते सर्वेपि प्रत्ययाः धातुभ्यः विहिताः सन्ति, धातुभ्यः योजिताः भवन्ति। अतः एतेषां सर्वेषामपि समूहस्य नाम अस्ति कृत्प्रत्ययाः इति नाम। तत्र बहवः प्रत्ययाः सन्ति, तेषां विषये वयम् अधुना पठामः। एतां कथां सावधानं पठत। पुरा नैमिषारण्ये कश्चन सन्यासी आसीत्। पुरा इति अव्ययं स्मरन्तु। पुरा पूर्वकाले इत्यर्थे पुरा इति अव्ययम्। वार्धक्ये वर्तमानः सः केनचित् कारणेन अन्धः संवृत्तः। वर्तते, वर्तेते, वर्तन्ते इति आत्मनेपदी धातुः, तस्मात् शानच् प्रत्ययः। शानच् प्रत्ययस्य विषये वयं गतकक्षायां चर्चां कृतवन्तः। शानच् प्रत्ययः वर्तमानकाले अर्थे, प्रेजेण्ट् टेन्स् इति उच्यते। इदानीं सन्देहः भवति, वार्धक्ये वर्तमानः सः केनचित् कारणेन अन्धः संवृत्तः पूर्वकाले खलु, तर्हि शत्रुप्रत्ययः वा शानच् प्रत्ययः वा युज्यते वा इत्युक्ते, यस्मिन् काले वार्धक्यं सः अनुभवन् अस्ति तस्मिन् काले यत् जायमानमस्ति तस्य कथनार्थं शत्रुप्रत्ययः वा शानच् प्रत्ययो वा प्रयोक्तुं शक्यते। अहं बाल्यकाले बहुकोलाहलं कुर्वन् आसम् इति वाक्यं। कृष्णः बहुकोलाहलं कुर्वन् आसीत्, नवनीतं चोरयन् आसीत्। यदा कृष्णः नवनीतं चोरयन् आसीत् तदा यशोदा तं तर्जितवती, తాడితవతి ఇది వాక్యం. ఎప్పుడైతే అతను దొంగలిస్తూ ఉన్నాడో ఇత్యర్థేపి
प्रत्ययः शत्रुप्रत्ययः शानच् प्रत्ययः च भवति। द्वयोः अर्थः समानः। अस्तु, इदानीं प्रकृतं कथाम् अनुसरामः। यस्मिन् समये सः वार्धक्ये आसीत् तस्य वार्धक्यावस्थायाम् इत्यर्थः। केनचित् कारणेन सः अन्धः संवृत्तः। सः प्रतिदिनम् अपि आश्रमस्य पुरतः वृक्षमूले उपविश्य ध्यानमग्नः भवति स्म। सः किं करोति? वृक्षस्य मूले उपविश्य ध्यानमग्नः भवति स्म। अत्र उपविश्य इत्यत्र कः प्रत्ययः अस्ति? लप्। ध्यानमग्नः इत्यत्र प्रत्ययः न, ध्यानमग्नः उत्तमं। क्तप्रत्ययः गतः लिखितः तथैव ध्यानमग्नः इति। मज धातुः मज्जति इति धातुः अस्ति। निमज्जति गणेशनिमज्जनमिति अस्ति खलु, स एव अत्र धातुः। मज्जति इति धातुः, तत्र मग्नः इति रूपं भवति। अथ कदाचित् तत्र आगतः कश्चन पुरुषः तं मुनिं पृष्टवान्, भोः सन्यासिन्, अनेन मार्गेण गन्तारः केऽपि त्वया दृष्टाः किम्? अनेन मार्गेण ये गच्छन्तः सन्ति तादृशाः जनाः दृष्टाः वा इति। गन्तारः इत्युक्ते गमनं ये कुर्वन्ति ते गन्तारः। यथा पठितारः, श्रोतारः, वक्तारः। अत्र कः प्रत्ययः अस्ति? लुट् कर्ता, प्रत्ययः भाता, स्मर्ता, श्रोता, वक्ता इत्यत्र तृच् प्रत्ययः अस्ति। गन्ता गन्तारौ गन्तारः, गन्त्री गन्त्रियौ गन्त्रियः, कर्त्री कर्त्रियौ कर्त्रियः स्त्रीलिङ्गे। गन्तारः भवता दृष्टाः किं? त्वया दृष्टाः। अत्र क्तप्रत्ययः अस्ति, कर्मणि प्रयोगः। क्तप्रत्ययः कर्मणि अस्ति। तदा वदति सः, न अहं जानामि इत्याह मुनिः प्रसन्नतया, अत्यन्तं प्रसन्नतया इत्यत्र प्रसन्नता इति भावार्थे तल् प्रत्ययः अस्ति, किन्तु एषः कृत् प्रत्ययः नास्ति। तस्य भावस्त्वतलौ इति वयं पठितवन्तः। वृद्धत्वं, शत्रुत्वं, क्रूरत्वम् इति त्व इति प्रत्ययः। तल् प्रत्ययः अस्ति क्रूरता, शत्रुता, एवमेव प्रसन्नता इत्यत्र क्तप्रत्ययः अस्ति। प्रसन्नः जनः, तत्र क्तप्रत्ययः। प्रसन्नस्य जनस्य या स्थितिः भवति, यः भावः भवति, सा प्रसन्नता इत्युच्यते। अत्र प्रसन्नः इत्यत्र क्तप्रत्ययः, प्रसन्नता इत्यत्र तल् प्रत्ययः, तद्धितप्रत्ययः अस्ति, न तु कृत् प्रत्ययः। प्रत्ययः महोदय? तत् वचनं श्रुत्वा सः जनः ततः निर्गतः। वचनम् इत्यत्र श्रवणं, वचनं, पठनं, धावनम् इत्यत्र सर्वत्र कः प्रत्ययः अस्ति? समीचीनं, ल्युट्। क्रियापदस्य भाववाचकः शब्दः भवति वचनं, श्रवणं, दर्शनं, तत्र ल्युट् इति प्रत्ययः। सः जनः ततः निर्गतः। नूतनप्रत्ययविषये अहं पृच्छामि। किञ्चित् कालस्य पश्चात् अपरः कश्चित् तं मुनिम् उपसृत्य अपृच्छत्, अये सन्यासिन्, भवान् विश्वसनीयः इति भवन्तं पृच्छन्नस्मि। अधुना अनेन मार्गेण केऽपि प्रयाताः किम्? अस्मिन् मार्गे केऽपि गतवन्तः वा इति। केन कारणेन वदन्नस्ति? भवान् विश्वसितुं योग्यः, विश्वसनीयः। अनियर् प्रत्ययस्य कर्मार्थः अपि अस्ति, योग्यार्थमपि अस्ति। विश्वसितुं योग्यः, विश्वसनीयः।
इत्यर्थः अस्ति। कर्मार्थः अपि अस्ति। पाठः पठनीयः, गीता पठनीया, पठितुं योग्या, अवश्यं पठनीया इत्यपि अर्थः अस्ति। अवश्यं पठनीया, पठितुं योग्य, कर्म इत्यादयः अर्थाः सन्ति। तव्यत् अनियर् इति द्वयोः प्रत्ययोः, तव्यत् अनियर् इति प्रत्ययोः द्वौ स्तः कर्मपदं बोधयन्ति, किन्तु योग्यम् अवश्यं कर्तव्यम् इति अर्थं बोधयन्ति। किं पृष्टवान् सः? अनेन मार्गेण के जनाः गतवन्तः वा, प्रयाताः वा इति। अत्र प्रयाताः इत्यत्र क्तः प्रत्ययः अस्ति। कर्तरिक्तः वा कर्मणिक्तः वा? कर्मणि न, कर्तरि कर्तरि केपि जनाः गतवन्तः वा, केपि जनाः प्रयाताः वा? जनाः कर्तारः सन्ति गमनस्य, आं महोदय। अतः कर्तारं बोधयन्ति। कर्तृ प्रत्ययः। अग्रे तमुवाच स सन्यासी किञ्चित् पूर्वं कश्चित् एतदेव पृष्ट्वा गतः। एकः आगतवान्, एतदेव वाक्यं पृष्ट्वा एकः गतवान्। तस्मात् ऋते, अतनि कंटे वेरे एवरू कूडा इत्यर्थे ऋते इति शब्दस्य प्रयोगः भवति। अतनि कन्ना वेरे एवरू वेळ्ळारु, अतनु ओक्कడే వెళ్ళాడు, अतनि कन्ना वेरे एवरू लेरु इत्यर्थे ऋते इति अव्ययप्रयोगः भवति। ऋते तस्मात्, तस्मात् मनुष्यात् ऋते अहं किमपि न जानामि, अन्यः कोऽपि गतवान् वा न वा इति अहं न जानामि। कारणम् अन्धः, द्रष्टुं न शक्नोति। यः पृष्टवान् तं जानाति सः इति उक्तवान्। कतिपयेषु क्षणेषु गतेषु पुनः कश्चित् मुनिं दृष्ट्वा तत्समीपं गत्वा, अये महात्मन्, भवान् ध्यानमग्नः इति जानन्नपि मम कर्तव्यम् अवश्यं निर्वहणीयं, तत्र मया न प्रमदितव्यम् इति धिया प्रश्नकरणे त्वरमाणः अस्मि। भवान् ध्यानमग्नः अस्ति तद् जानामि, जानन् శత్రుప్రత్యయः। తెలుసుకుంటూ తెలిసినవాడైనప్పటికీ పృచ్ఛన్నస్మి। కారణం కిం? మమ కర్తవ్యం అవశ్యం నిర్వహణీయం, అనియర్ ప్రత్యయः। తత్ర మయా न प्रमदितव्यं, प्रमादः न करणीयः, तत्र तव्यत् प्रत्ययः। द्वयमपि अवश्यम् इत्यर्थे अस्ति। अवश्यं प्रमादः न करणीयः, अवश्यं कार्यं करणीयम् इत्यर्थे तव्यत् अनियत् प्रत्ययोः प्रयोगः अत्र अस्ति इति धिया प्रश्नकरणे त्वरमाणः अस्मि। त्वरमाणः इत्यत्र कः प्रत्ययः? शानच्। शानच्। वयं गतकक्षायां पठितवन्तः। त्वरते इति धातुः, तस्मात् त्वरमाणः। त्वरयति इत्यपि धातुः अस्ति, परस्मैपदिरूपं। त्वरते इति आत्मनेपदिरूपमपि अस्ति। अतः मां क्षाम्यतु भवान्। शत्रुसैनिकाः अत्र सञ्चरन्तः सन्ति इति श्रुतं। सञ्चरन्तः इत्यत्र शत्रुप्रत्ययः, श्रुतम् इत्यत्र क्तप्रत्ययः। अतः तान् अन्विष्यद्भिः अस्माभिः अत्र आगतम्। अत्र अस्माभिः आगतम्। अस्माभिः इत्यस्य विशेषणमस्ति अन्वेषणं कुर्वद्भिः अस्माभिः। अत्र अन्विष्यद्भिः इत्यत्र शत्रुप्रत्ययः अस्ति। अन्विष्यन्, अन्विष्यन्तौ, अन्विष्यन्तः। एवं तृतीया बहुवचने अन्विष्यद्भिः, వెతుకుతున్నవారైనటు వెతుకుతూ మేము ఇక్కడికి వచ్చాము इत्यर्थे अन्विष्यन् इति पदम् अस्माभिः इत्यस्य विशेषणम्। अतः अस्माभिः इत्यत्र तृतीया बहुवचनम्, अन्विष्यद्भिः इत्यत्रापि तृतीया बहुवचनं। ह्यस्तनकक्षायां वयं पठितवन्तः। शत्रुशानच् विशेषणरूपेण यल्लिङ्गं यद्वचनं या च विभक्तिः इति नियमानुसारं समानलिङ्गं समानवचनं समानविभक्तिः च भवति इति गतकक्षायाम् अस्माभिः पठितमस्ति। अस्माभिः अन्विष्यद्भिः, अत्र
अन्विष्यति इति वर्तमानकालः, शत्रु अन्विष्यन् यकारः अपि भवति। तद्विषये भवान् किमपि जानीयात्। कतिचन जनान् वयं पश्यन्तः आगताः, भवान् जानीयात् प्रायः सम्भावनार्थे लिङ्लकारः इति कारणेन भवन्तं पृच्छामि इति अवदत्। तमपि सः मुनिः उक्तवान् पूर्ववदेव अहं न जानामि, अन्ये बहवः गतवन्तः इत्यहं न जानामि, एकः गतवान् तमन्विष्य द्वितीयः गतवान्, तद्वयं विहाय अन्यः कोऽपि नागतवान् इति भावम् उक्तवान्। नाम बहुवचने केऽपि गतवन्तः वा इति सः पृच्छन्नस्ति। यः कोऽपि आगच्छति, बहवः तु न गतवन्तः, एकः एव गच्छन्नासीत्, तान् विहाय अन्यं न जानामि इति उत्तरम् उक्तवान्। ततः किञ्चित् कालम् अतीतः, तदानीम् अपरः कश्चित् आगत्य मुनिं भक्त्या प्रणम्य अवोचत्, अयि मुनिवर्य सादरं वन्दे, भवतः दर्शनं प्राप्तं यत् तत् जन्मान्तरीयसुकृतस्य फलम् इति। पूर्वजन्मसुकृतफलम् इति कथनं। जन्मान्तरेण एतत् जन्म भवति जन्म, जन्मान्तरम् इत्युक्ते वेरొక जन्मलो, अग्रिमजन्मनि पुण्यं यत् कुर्मः तस्य फलम् इदानीं प्राप्तुं न शक्नुमः। अतः पूर्वजन्मनः उत्तमकार्यस्य फलं भवतः दर्शनं। महापुरुषाणां दर्शनं तथा सरलतया न भवति, पूर्वजन्मकृतपुण्यकारणेन भवति इति तद्वदन्नस्ति सः। जन्मनः अन्तरम् अन्यत् जन्म जन्मान्तरम्, अत्र समासः अस्ति, अन्यत् जन्म जन्मान्तरम् इति शब्दः। आशीर्भिः माम् अनुगृह्णातु, माम् आशीर्वचने अनुग्रहं करोतु इति उक्तं। किञ्च मम आगमने कारणं निवेदयितुमिच्छामि। अस्माकं घातकाः, सम्पदाम् अपहारकाः, प्रजानां पीडकाः केचन शत्रुसैनिकाः एतं प्रदेशं प्राविशन् इति गुप्तचरनेता अवोचत्। घातकाः इत्युक्ते दुर्मार्गाः, हन्तकुलु इत्यर्थः वक्तुं शक्यते। सम्पदाम् अपहारकाः, अपहरन्ति इति चोराः। प्रजानां पीडकाः, ये पीडां कुर्वन्ति ते पीडकाः। अत्र सर्वत्रापि क इति प्रत्ययः अस्ति, सर्वत्र अक इति सामान्यमस्ति। अत्र प्रत्ययः अस्ति नुवुल् इति प्रत्ययः, नवुल् नास्ति, नुवुल्, नकारः उकारः ल, नुवुल्। कृपया अहं प्रश्नं करोमि, उत्तरं वदन्तु। भवतां स्पर्धा मास्तु, इदानीम् अहं प्रथमम् उक्तवान् इति स्पर्धा मास्तु, कृपया शृण्वन्तु। प्रजानां पीडकाः, यथा कारकं, घातकं, पीडकं, एते सर्वेपि अक इति अद्ते योजिताः भवन्ति। अन इत्यत्र ल्युट्, अक इत्यत्र नुवुल् इति प्रत्ययाः भवन्ति सामान्यतया। अग्रे पीडकाः केचन शत्रुसैनिकाः एतं प्रदेशं प्राविशन् इति गुप्तचरनेता। नेता शब्दस्य अर्थः अस्ति नायकः। नायकः इत्यत्र पुनः नुवुल् प्रत्ययः। नेता इत्यत्र कः प्रत्ययः अस्ति? इदानीं वदन्तु उत्तरं। तृच् प्रत्ययः। सुन्दरं, समीचीनं। तदत्र आगतः अस्मि, तदर्थम् अहम् अत्र आगतवान् इति उक्तवान् सः। तत्कृपया तद्विषये यत् ज्ञातव्यं तद्वक्तव्यं। भवान् अस्मिन् विषये किमपि जानाति चेत् वदतु इति। तदा सन्यासी, अयि महाराजा विजयस्व, शत्रुसैनिकानां विषये मया कोऽपि न ज्ञायते, शत्रुसैनिकानां विषयः मया कोऽपि न ज्ञायते, यतः अहम् अन्धः। एतावदेव जानामि यत् इतः पूर्वं कश्चन सैनिकः, सेनानायकः, मन्त्री च माम् एतदेव अपृच्छत्। कश्चन सैनिकः गतवान्, तस्य पृष्ठतः सेनानायकः आगत्य पृष्टवान्, अनन्तरं मन्त्री आगत्य मां पृष्टवान्, एतदेव अपृच्छन्। इदानीं तु स्वयं महाराजः भवान् पृच्छति इति अवदत्। तत् आकर्ण्य राजा आकर्ण्य ल्यप्
भृशं विस्मयमानः विस्मयते इति आत्मनेपदी शानच् प्रत्ययः। पुनः अपृच्छत् अयि महात्मन् अन्धेनापि भवता भवान् अन्धः अस्ति तथापि भवता अन्धः भवान् अन्धेनापि भवता आगतानाम् अस्माकम् अभिज्ञानं कथं प्राप्तं भवान् अस्मिन् विषये कथं ज्ञातवान् इति। किं भवतो दिव्यदृष्टिः अस्ति भवतः दिव्यदृष्टिः अस्ति वा इति। सन्यासी हसन् अब्रवीत् इदानीं वदन्तु दिव्यदृष्टिः इत्यत्र कः समासः अस्ति कोऽपि वक्तुं शक्नोति? विशेषणपूर्वपद कर्मधारय दिव्या दृष्टिः समीचीनम्। अग्रे चलामः। हसन् शत्रुप्रत्ययः अत्र कापि दिव्यदृष्टिः न आवश्यकी अत्र कापि दिव्यदृष्टिः न आवश्यकी तस्य जनस्य भाषणपरिपाटी एव तस्य स्थानस्य योग्यतायाः च ज्ञापिका अभवत्। अत्र भवतः एवं अन्ये ये त्रयः आगताः भवतां चतुर्णामपि भाषणशैली भाषणपरिपाटी इत्युक्ते भाषणशैली एव भवतां योग्यतां प्रदर्शयति योग्यतायाः ज्ञापिका జ్ఞాపకము చేసేటువంటి వస్తువు किं भवतां भाषणशैली यथा स्मारिका ज्ञापिका कारिका इत्यत्र इका इति प्रत्ययः अस्ति तत्रापि कप् प्रत्ययः अस्ति। अस्तु तद्विषयेपि अग्रे वयं पठामः। तत् श्रुत्वा अत्र नुवुल् प्रत्ययः नास्ति नुवुल् यत्र अस्ति तत्र अका इत्येव आगच्छति इति स्मर्तव्यम्। तत् श्रुत्वा राजापि तद्वचनम् अङ्गीकृत्य पुनः तं नमस्कृत्य ततः अग्रे गतवान्। अस्यां कथायां स्थूलाक्षरैः मुद्रितानि पदानि कृदन्तानि इति कथ्यन्ते। सर्वत्र एतेषां पदानां नाम अस्ति कृदन्तानि पदानि। कारणं किं वदति यतः एतेषां पदानाम् अन्ते विद्यमानस्य प्रत्ययस्य कृत् इति नाम कृत् अन्ते यस्य सः कृदन्तः बहुव्रीहि समासः। ते के सन्ति इत्युक्ते अत्र केचन सन्ति लिस्टेड् सूच्यां कतिचन प्रत्ययाः अत्र सन्ति इतोपि सन्ति बहवः तव्यत् अनियर् नुवुल् तृच् त्वा तुमुन् ल्युट् क्ता क्तवतु शत्रु शानच् ल्यप् ल्यप् अत्र नास्ति योजयितुं शक्नुमः। इतोपि बहवः सन्ति एते प्रसिद्धाः व्यवहारे अत्यन्तम् उपयोगिनः कर्तृप्रत्ययाः। प्रतिदिनं यदा वयं भाषणं कुर्मः तत्र मध्ये मध्ये एते प्रत्ययाः अवश्यं भवन्ति। एतेषु तव्यत् अनियर् क्त्वा तुमुन् क्ता क्तवतु शत्रु शानच् एते प्रत्ययाः विविधेषु प्रसंगेषु अस्माकं व्यवहारे पठिताः एव अस्माकं पूर्वतनपाठेषु प्रसंगेषु अस्माभिः ज्ञाताः एव। इदानीम् उदाहरणार्थं पश्यन्तु। कर्मचारिभिः समये कार्यालयः गन्तव्यः अत्र अस्ति तव्यत् प्रत्ययः। एकैकस्य प्रत्ययस्य किञ्चित् उपस्थापनं कृत्वा अग्रे गच्छामि। तव्यत् प्रत्ययः कर्मणि एव भवति। आवश्यकं चेत् लिखन्तु कुत्रापि। तव्यत् प्रत्ययः अनियर् प्रत्ययः द्वावपि अवश्यं कर्मणि एव कर्तरिप्रयोगः न भवति। इत्युक्ते एतत् पदं कर्मपदं सूचयति। गन्तव्यं कः गन्तव्यः कार्यालयः कार्यालयशब्दः अत्र वाक्ये कर्मपदं। कर्तृपदं किम् अस्मिन् वाक्ये कर्मचारी कर्मचारिभिः इति तृतीया अस्ति। एतत् क्रियापदं कर्मपदं बोधयति कर्तृपदं तृतीयायां भवति कर्मपदं प्रथमाविभक्तौ नाम तेन पदेन यत् उच्यते तत् तस्यां विभक्तौ भवति। गन्तव्यः प्रथमाविभक्तिः अतः प्रथमाविभक्तिः कार्यालयः इत्यस्य कर्मणः प्रथमा अस्ति यत् कर्तुः तृतीया भवति। कस्मिन् प्रयोगे
कर्मणि कर्मणि प्रयोगे अतः तव्यत् प्रत्ययः कर्मपदं बोधयति कर्मणि प्रयोगे तस्य प्रयोगः भवति। अनियर् प्रत्ययः अपि अस्य अग्रे तस्यापि अर्थः समानः। सर्वेणापि देशहितं चिन्तनीयं। किं चिन्तनीयं? देशहितं। केन? मया, युष्माभिः, भवद्भिः, भवतीभिः, सर्वैः इत्यर्थे सर्वेण इत्युक्ते प्रत्येकं जनेन इत्यर्थः। सर्वेण इति यद्यपि एकवचनमस्ति, सर्वशब्दस्य अर्थः एषः अस्ति प्रत्येकं जनः। अत्र प्रत्येकं जनः इति एकवचनमेव अस्ति, किन्तु सर्वान् जनान् सूचयितुं समर्थं पदम्। अतः सर्वेणापि इति एकवचने भवति चेदपि सर्वान् सूचयति। सर्वैः देशहितं चिन्तनीयम् इत्यपि दोषः नास्ति। पदद्वयमपि बहुवचनार्थं बोधयितुं समर्थमस्ति। सम्यक्। तर्हि तव्यतनियर् विषये स्पष्टमस्ति? आं महोदय। आम् आम् सुन्दरं। तर्हि एतस्य प्रयोगः तव्यत् मध्ये भवति। यथा शानच् विषये पठितवन्तः तथैव अत्रापि वाक्यप्रयोगे पुनः विभक्तयः परिवर्तिताः भवन्ति। यथा कार्यालयः गन्तव्यः अस्ति, वाक्यं कथं वक्तुं शक्नुमः? मया गन्तव्ये कार्यालये घटी न भवति इति वाक्यं चिन्तयन्तु। घटी नास्ति, कुत्र नास्ति? कार्यालये नास्ति। कः कार्यालयः? मया यः गन्तव्यः सः कार्यालयः, किन्तु घट्याः आधारः अस्ति कार्यालयः इति कारणेन तत्र सप्तमी भवति। तादृशवाक्यमपि शुद्धमेव। मया गन्तव्ये कार्यालये घटी नास्ति इत्यपि वाक्यानि अग्रिमवाक्ययोजनसन्दर्भे तत्र भिन्नविभक्तयः अपि तत्र भवन्ति इति स्मर्तव्यम्। अस्तु, तर्हि तव्यतनियर् समापितवन्तः। अग्रे क्त्वा सीतारामः चायं पीत्वा कार्यं करोति इति वाक्यं। प्रथमं चायं पिबति, तत् समाप्य द्वितीयकार्यस्य आरम्भं करोति। यदा एतादृशस्थितिः भवति तत्र पूर्वकालिकक्रियायाः क्त्वा इति प्रत्ययः भवति। టీ తాగి పని చేసుకుంటాడు. పని చేయడం అనేది ఉత్తర కార్యం. దాని ముందర పూర్వకార్యం ఏమిటి? టీ తాగడము. సో పూర్వకాలిక క్రియకు క్త్వా ప్రత్యయము వస్తుంది. టీ తాగి, చూసి, విని इति प्रयोगाः ये सन्ति तत्र क्त्वा इति प्रत्ययः भवति. नाम स्थितिम् अवगच्छन्तु. कार्यद्वयमस्ति, एकं कार्यं समापयति, ततः द्वितीयकार्यं करोति. समानकाले न, समानकाले चेत् शत्रुप्रत्ययः शानच् प्रत्ययः. भिन्नभिन्नकाले नाम पूर्वमेकं कार्यम् अनन्तरं द्वितीयं कार्यं, तर्हि पूर्वकालिकक्रियायाः क्त्वापि भवति, ल्यप् अपि भवति. ल्यप् कदा भवति? उपसर्गसहितधातोः इति वयं जानीमः. अग्रे उद्यमपतिः वाणिज्यं विस्तारयितुं प्रवासं करोति. सः एकं कार्यं करोति, प्रवासं करोति, यात्रां करोति. तस्य किमपि उद्देश्यमस्ति, किमपि लक्ष्यमस्ति. एतत् कर्तुम्, एतत् साधयितुम्, एतत् कार्यनिमित्तम् इति यत्र भावः अस्ति तर्हि तस्य निमित्तकार्यस्य तुमुन् प्रत्ययः भवति. यथा वयं सर्वेपि तिरुमलां गच्छामः. किमर्थं गच्छामः? देवदर्शनार्थं, दैवदर्शनं द्रष्टुं तिरुमलां गच्छामः. विद्यालयं गच्छामः. किमर्थं गच्छामः? पठनार्थं अध्ययनार्थं पठितुं गच्छामः. अत्र सर्वत्रापि तुमुन् इति प्रत्ययः भवति. नाम कार्यद्वयं भिन्नभिन्नसमये करोति, किन्तु एकस्य कार्यस्य उद्देश्यम् अपरं कार्यं. प्रवासः इति कार्यं वाणिज्यविस्तारस्य निमित्तमस्ति. अतः विस्तारनिमित्तम् इत्यर्थे विस्तारयितुम् इति तुमुन् प्रत्ययः भवति.
अत्र क्त्वा तुमुल् ल्यप् एतेषां त्रयाणां विषये स्मर्तव्यं। क्त्वा प्रत्यययोजनानन्तरं वा ल्यप् प्रत्यययोजनानन्तरं वा तुम् प्रत्यययोजनानन्तरं वा तत् पदम् अव्ययं भविष्यति। नाम लिङ्गविभक्तिवचनानि न भवन्ति। पुंलिङ्गे एकं रूपं, स्त्रीलिङ्गे एकं रूपं, नपुंसकलिङ्गे एकं रूपम्, एकवचने एकं, द्विवचने एकं, बहुवचने एकं रूपम् इति रूपभेदः न भवति। सर्वत्र समानं रूपम्। अव्ययविषये उक्तवन्तः खलु, सर्वविभक्तिषु सर्ववचनेषु सर्वासु अवस्थासु यस्य रूपं समानं तत् अव्ययम्। तर्हि क्त्वा तुमुल् ल्यप् प्रत्ययाः यत्र भवन्ति तत् अव्ययं भवति। सीतारामः चायं पिबति चेदपि पीत्वा एव, सीता पिबति चेदपि पीत्वा एव भवति। अतः क्त्वा तुमुल् ल्यप् अव्ययान्तानि भवन्ति इति स्मर्तव्यं। तव्यतनियर् कर्मपदम् उपयुज्य वदन्ति। कर्मपदं यदि पुंलिङ्गः गन्तव्यः, कर्मपदं यदि स्त्रीलिङ्गे अस्ति गन्तव्या, कर्मपदं यदि नपुंसकलिङ्गे अस्ति गन्तव्यम् इति भिन्नं भवति। एषः भेदः। क्त्वा तुमुल् ल्यप् विषये स्पष्टता अस्ति? आं महोदय। अस्तु, अग्रिमं बिन्दुं पश्यामः। क्ता क्तवतु इति प्रत्ययद्वयं, तेन उचिता कार्ययोजना कृता। क्तप्रत्ययः सुभाषिणी अद्य प्रशंसार्हं कार्यं कृतवती। अत्र क्तवतु प्रत्ययः। एतयोः द्वयोः अपि प्रयोगः भूतकालार्थे भवति। प्रथमः नियमः, क्तवतु भवतु क्ता भवतु భూతకాలార్థే భవతి. రూపం, వీటి యొక్క రూపాలు రెండు కూడా దగ్గరగా ఉంటాయి. కథం? క్తవతు మధ్య క్తా అస్తి, క్తా इति प्रत्ययः कृत इति अस्ति. क्तवतु मध्ये कृतवती इति अस्ति. वती इति नूतनतया योजितं भवति क्तवतु प्रत्यये. प्रक्रिया अंत समानं. गतवान् गतं, श्रुतवान् श्रुतं. ఈ రెండిట్లో కూడా ప్రక్రియ అంతా సమానం. అంటే ధాతువునకు ప్రత్యయానికి జరగవలసిన క్రియలు, సంధులు ఏవైతే ఉన్నాయో అవన్నీ సమానంగా ఉంటాయి. తప్రత్యయంలో గత, కృత, శ్రుత, ధృత ఏవం భవతి. తవతు मध्ये గతవతి, గతవాన్, గతవత్ इति रूपाणि भवन्ति. कृतशब्दः अकारान्तः भवति, कृतवान् इति तकारान्तः भवति. एष एव भेदः इति द्वितीयं. तृतीयमस्ति कृतवती कृतवान् इति क्तवतु प्रत्ययः भूतकालार्थे कर्तृर्थे एव भवति, कर्तारमेव बोधयति. सुभाषिणी कृतवती, रामः कृतवान्, छात्रः गतवान्, युवकः पठितवान् इति कर्तारमेव बोधयति. क्तप्रत्ययः क्वचित् कर्तारं बोधयति, क्वचित् कर्मपदमपि बोधयति इति वयम् अस्मिन्नेव पाठ्यक्रमे क्तप्रत्ययं पठितवन्तः. तत्र उक्तमस्ति यथा अकर्मकधातुभ्यः एवं न क्षम्यतां, क्तप्रत्ययः कर्तरी भवति, गप्त्यर्थकधातुभ्यः कर्तरी कर्मणि च भवति. सामान्यधातुभ्यः कर्मणि भवति इति व्यवस्थां वयं क्तप्रत्ययस्य पाठे पठितवन्तः विस्तृतरूपेण. एतस्य सारः एषः अस्ति. क्तवतु प्रत्ययः सर्वदा कर्तारं बोधयति. क्तप्रत्ययः क्वचित् कर्तारं बोधयति, क्वचित् कर्म अपि बोधयति. यथा रामः विद्यालयं गतः, रामः कर्ता गतः, रामेण विद्यालयः गतः. अतः कः गतः? विद्यालयः. केन? रामेण. कर्मणि प्रयोगः. क्तप्रत्ययः कर्तरि प्रयोगे अपि भवति, कर्मणि प्रयोगे अपि भवति इति ज्ञातव्यम्. अत्र प्रश्नः अस्ति कस्यापि? महोदय, ऋते तस्मात् अहं किमपि न जानामि. तत्र ऋते विना अर्थे तु न प्रयुक्तः. कस्मिन् अर्थे प्रयुक्तः?
तेलुगु भाषायाम् अतनि कण्ठे तं परित्यज्य अन्यः कोऽपि नास्ति इत्यर्थः अस्ति। यथा रामात् ऋते अन्यं देवम् अहं न जानामि। रामुनि कण्ठे, तेलुगु भाषायां कण्ठे इति अस्ति खलु, सः अर्थः ऋते इति शब्दस्य अर्थः। अस्तु, भवतु। क्ता क्तौ तु विषयद्वयं समाप्तं खलु। अग्रे सैनिकाः देशरक्षणं कुर्वन्तः भवन्ति। सैनिकाः देशरक्षणं कुर्वन्ति इति सामान्यं वाक्यं। ते एकं दिनं वा दिनद्वयं न, 24/7 365 डेस् किं कुर्वन्ति? देशरक्षणं कुर्वन्तः भवन्ति। प्रेजेंट कंटिन्यूस टेन्स, रक्षण చేస్తూ ఉంటారు इत्यर्थे शत्रुप्रत्ययः भवति। कंटिन्यूस टेन्स इति वयं वदामः। तस्मिन् अर्थे शत्रु भवति। ज्वरबाधया तस्य शरीरं कम्पमानम् अस्ति, शानच् प्रत्ययः। एतयोः द्वयोः अपि अर्थः समानः, किन्तु शत्रुप्रत्ययः केवलं परस्मैपदिधातूनां, शानच् प्रत्ययः केवलम् आत्मनेपदिधातूनाम्। उभयपदिधातूनां शत्रुप्रत्ययः अपि भवति, शानच् प्रत्ययः अपि भवति इति ज्ञातवन्तः। शानच् प्रत्ययः कर्तरि अपि भवति, कर्मणि अपि भवति इति विषयं गतपाठे अस्माभिः ज्ञातमस्ति। तर्हि एतानि वाक्यानि वयं पठितवन्तः। अत्र कस्यापि प्रश्नः स्यात् पृच्छन्तु, नो चेत् अग्रिमपाठं वयं पठामः। एतावत्पर्यन्तं वयं पृथक् पृथक् पठितवन्तः, समस्या नास्ति। इदानीं यद्वयं पठामः तत्र प्रत्ययः इति नाम्ना वयं न पठितवन्तः, किन्तु शब्दप्रयोगं कृतवन्तः। एतस्मिन् विषये अस्माभिः विशेषरूपेण न पठितं, तथापि प्रयोगं वयं कुर्मः। तेषां विषये वयं किञ्चित् पठामः। आचार्यमुपसंगम्य राजा वचनमब्रवीत्। धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुत्सवः मामकाः पाण्डवाश्चैव किमकुर्वत संजय, प्रथमः श्लोकः। द्वितीयः श्लोकः दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तथा राजा वचनमब्रवीत्। आचार्य महती चिमु। द्वितीयश्लोकः, तृतीयश्लोकं भवती गतवती। द्वितीयश्लोके प्रथमाध्यायस्य दुर्योधनः, एकवारं कस्य मैक् आनस्य एकवारं पश्यन्तु। आचार्यस्य द्रोणाचार्यस्य समीपं गत्वा राजा दुर्योधनः वचनम् अब्रवीत् इत्यत्र आचार्यं द्वितीया, उपसंगम्य ल्यप्, राजा नकारान्तशब्दः, अब्रवीत् उक्तवान्। किम् उक्तवान्? वचनम्। अत्र वच धातुः अस्ति, तस्मात् लिट् इति प्रत्ययः अस्ति। एतस्य अन्यानि उदाहरणानि श्रवणं, भाषणं, पठनं, लेखनं, दर्शनं, कूर्दनं, चर्वणं, नाशनं, स्पर्शनम् इति तेलुगुभाषायामपि वयं प्रयोक्तुं शक्नुमः, प्रयोगं कुर्मः प्रतिदिनम्। अत्र प्रत्ययः अस्ति लिट्। क्रियां बोधयति, भावं बोधयति, धातोः अर्थं बोधयति। वचनं वाक्यम् इत्यर्थं बोधयति। भाषणं वार्तालापः इति भावं बोधयति। दर्शनं चूडणम् इति भावं, धातोः यः भावः आसीत् तं बोधयति लिट् प्रत्ययः। एतद् सामान्यतया नपुंसकलिङ्गे भवति, क्वचित् पुंलिङ्गे अपि प्रयोगः दृश्यते, चिन्ता नास्ति। न स्त्रीलिङ्गे प्रयोगः न भवति, पुंलिङ्गे क्वचित् प्रयोगः, अधिकतया एतस्य प्रयोगः नपुंसकलिङ्गे भवति। अग्रे नायकाः मम सैन्यस्य संज्ञार्थं तान् ब्रवीमि ते। मम सैन्यस्य नायकाः एते सन्ति भवतः संज्ञार्थं, भवतः ज्ञानार्थं, अथवा भवान् जानीयात्, నీకు తెలియచేయడం కోసం చెప్తున్నాను इति वाक्यं वदति। नायकाः, मम इति सामान्यः शब्दः, सैन्यस्य इति संज्ञा सूचना संज्ञार्थं तान् ब्रवीमि इति अन्यपदानि स्पष्टानि सन्ति।
नायकाः इत्यत्र नयति इति नायकः, यः सर्वान् अग्रे स्थित्वा नयति, यथा नेता इति वयं वदामः तद्वत् यः सर्वान् अग्रे स्थित्वा नयति सः नायकः। अत्र नी धातुः ल्युट् प्रत्ययः कर्तारं बोधयति, कर्तृर्थे ल्युट् प्रत्ययः एषः। नायकः, गायकः, स्मारकः, धावकः, एतानि पदानि सन्ति। अक इति पदानि भवन्ति, इका इति भिन्नमस्ति। नायकः इत्यत्र कर्ता इत्यर्थः। నూల్ కాదండి, దిస్ ఇస్ నాట్ నూల్ ప్రత్యయ, నాయక నూల్ కాదా? नूल् नूल् एव, वचनं ल्युट्, नायक इत्यत्र Okay. नुवुल् एव, सत्यं नुवुल् प्रत्ययः एव अस्ति। इदानीं सर्वेषां धातूनां नुवुल् प्रत्ययः भवति। कर्ता यः तत् कार्यं करोति, नाम यः नयति सः नायकः, यः गायति सः गायकः, यः पठति सः पाठकः, यः पश्यति सः दर्शकः। एतत् पुंलिङ्गे अपि भवति, स्त्रीलिङ्गे अपि भवति। यदि कर्तृपदं नपुंसकलिङ्गे अस्ति तर्हि नपुंसकलिङ्गे अपि भवति, किन्तु सामान्यतया लोके कर्तृपदम् इत्युक्ते पुंलिङ्गस्त्रीलिङ्गयोः व्यवहारः अधिकतया भवति इति कृत्वा पुंलिङ्गे स्त्रीलिङ्गे प्रयोगः अधिकतया दृश्यते। नायकः पुंलिङ्गे, नायिका स्त्रीलिङ्गे, ज्ञापकः पुंलिङ्गे, ज्ञापिका स्त्रीलिङ्गे, कारकः पुंलिङ्गे, कारिका स्त्रीलिङ्गे। एवं सर्वत्रापि स्त्रीलिङ्गे इका इति भवति, पुंलिङ्गे अकः अकः इति रूपाणि भवन्ति। स्पष्टं? कः प्रत्ययः अस्ति अत्र? नुल् प्रत्ययः अस्ति। నూల్ అండ్ స్లింగ। अर्थः कः? ल्युट् अर्थः बोधयति, ल्युट् कर्तारः। कर्ता, अर्थः अस्ति कर्ता, प्रत्ययः अस्ति नुवुल्। ल्युट् प्रत्ययः क्रिया अथवा भावः, प्रत्ययः अस्ति ल्युट् प्रत्ययः। प्रथमवाक्ये ल्युट् प्रत्ययः, तस्य अर्थः अस्ति इस् इक्वल् टु भावः अथवा क्रिया अथवा कार्यं, कर्मापि नास्ति, कार्यं पनि। द्वितीयवाक्ये नुवुल् प्रत्ययः अस्ति, तद् इस् इक्वल् टु कर्ता। पुंलिङ्गे नायकः, स्त्रीलिङ्गे नायिका इति। अत्र नायकाः इति दीर्घः अस्ति बहुवचने, नायकाः मम सैन्यस्य इति। वाक्यद्वयं स्पष्टमस्ति? अग्रिमं वाक्यं वदामि। ज्ञानं विज्ञानसहितं यद् ज्ञात्वा मोक्षसे शुभं, मोक्षसे अशुभात्, अशुभात् कार्यात् भवान् मोक्षसे। किं? यस्य ज्ञानेन भवान् अशुभकार्यात् मोक्षं प्राप्नोति। तत् कीदृशं कार्यं? ज्ञानं विज्ञानसहितं। ज्ञानम् इत्युक्ते नालेड्ज्, विज्ञानम् इत्युक्ते सैण्टिफिक् नालेड्ज् इति वक्तुं शक्नुमः। नाम तर्कसङ्गतं ज्ञानं। ज्ञानम् इत्युक्ते विचारः आदानप्रदानं भवति, विषयं जानीमः, विषयज्ञानं भवति। किन्तु विज्ञानशब्दस्य अर्थः अस्ति तर्कसङ्गतम्। एतद् युक्तायुक्तविवेचनं कर्तुं वयं शक्नुमः, यदा सैन्स् इति वयं वक्तुं शक्नुमः। तादृशं ज्ञानं, विज्ञानसहितं ज्ञानं प्राप्य भवान् अशुभकर्मणः मोक्षं प्राप्तुं शक्नोति। अत्र ज्ञानं विज्ञानम् इति पदद्वयेपि ल्युट् प्रत्ययः एव अस्ति। ज्ञाधातुः जानाति, जानीतः, जानन्ति, तत्र ल्युट् प्रत्ययः ज्ञानम् इति पदम्। गतिर्भर्ता प्रभुः साक्षी निवासशरणं सुहृत्। गतिः ना गति इति तेलुगु भाषायां वदामः खलु तदेव। गतिः भर्ता प्रभुः, साक्षात् ईश्वरः मम गतिः अस्ति अथवा मम भर्ता अस्ति इति वाक्यं। गतिः भर्ता प्रभुः, साक्षी क्षम्यतां, गतिः भर्ता
प्रभुः साक्षी निवासः शरणं सुहृत् इति वाक्ये मम गतिः अन्या गतिः नास्ति इत्युक्ते भर्ता। अत्र भर्ता शब्दस्य अर्थः अस्ति भरितुं समर्थः, नाम मम भारं यः वोढुं शक्नोति सः, अथवा मां यः वहति सः भर्ता इति। अत्र तृच् प्रत्ययः अस्ति। कर्ता, श्रोता, धाता, दाता, यः दानं करोति सः दाता। वेत्तासि वेद्यं च परं च धाम। वेत्ता असि, भवान् तस्य ज्ञाता असि, त्वं तस्य ज्ञाता असि। विदधातुः अस्ति ज्ञानम् इत्यर्थः। वेदः अस्ति खलु, वेदः इत्यत्र मूलधातुः अस्ति विदधातुः, तस्मात् तृच् प्रत्यये वेत्ता तेलिसिनवाडु इत्यर्थः। अत्रापि तृच् प्रत्ययः अस्ति। त्वं वेत्ता असि इति कृष्णम् अर्जुनः वदति। त्वं वेत्ता असि, वेद्यं च परं धाम इति अग्रिमं पश्यामः। अत्र भर्ता, वेत्ता, श्रोता, कर्ता इत्यादिषु सर्वत्रापि तृच् प्रत्ययः ऋकारान्तः प्रत्ययः। स्पष्टं? यस्य अर्थः अस्ति कर्ता, आ पनि చేసేవాడు। वेत्ति इति वेत्ता, करोति इति कर्ता, शृणोति इति श्रोता, ददाति इति दाता इति कर्ता इत्यर्थः अस्ति। पुंलिङ्गे कर्ता, स्त्रीलिङ्गे कर्त्री। पुंलिङ्गे वेत्ता, स्त्रीलिङ्गे वेत्री। पुंलिङ्गे दाता, स्त्रीलिङ्गे दात्री। श्रोता, श्रोत्री इति ईकारान्तः शब्दः भवति स्त्रीलिङ्गे। स्पष्टमस्ति एतावत्पर्यन्तम्? अस्तु, प्रश्नः नास्ति इति आम् महोदय, आम् महोदय। सम्यक्। अग्रिमं वाक्यं पठामः। अधिष्ठानं तथा कर्ता करणं च पृथक् विधम्। अत्र अर्धे न प्रविशामि, यतः समयः अपर्याप्तः भवति। अधिष्ठानं, स्था धातु, तिष्ठति, तिष्ठता, तिष्ठन्ति इत्यत्र ल्युट् प्रत्ययः। कर्ता तृच् प्रत्ययः। करणं पुनः ल्युट् प्रत्ययः। अना अना इति आगच्छति ल्युट्। ता इति आगच्छति तृच्। नयनं छिन्दन्ति शस्त्राणि, नयनं दहति पावकः। पूङ् पवने इति धातुः, तस्मात् अका इति प्रत्ययः। पूङ् पवने इति धातुः, यः पवित्रीकरोति इत्यर्थः। अत्र पावकः कः अस्ति इत्युक्ते अग्निः। अग्निः सर्वमपि पवित्रीकरोति। पवित्रं చేస్తాడు తగలబెట్టేసి, नाम यः दोषः अस्ति तद्दोषं निवारयति इति पावकः इस् इक्वल् टु अग्निः। किन्तु पावकशब्दस्य अर्थः कः? यः पवित्रीकरोति इति कर्तृर्थे नुवुल् प्रत्ययः अस्ति। उदाहरणं पठितवन्तः खलु, नायकः, पावकः, कारकः, दर्शकः इत्यादीनि। अष्टमं वाक्यं। शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः। आसनम् इत्यत्र असभुवि इति धातुः अस्ति। अस्ति, स्तः, सन्ति इत्येव। आस्ते, आसाते, आसते इति एकः धातुः अस्ति। आस्ते इत्युक्ते उपवेशनम् इत्यर्थः। तस्मात् नुवुल् प्रत्यये आसनं नाम उपवेष्टुं योग्यं स्थानम् इत्यर्थः। अत्रापि नुवुल् प्रत्ययः अस्ति, भावार्थं बोधयति। इदानीम् एतेषु वाक्येषु स्थूलाक्षरैः मुद्रिताः सर्वेपि शब्दाः कृदन्ताः सन्ति। क्रमशः तेषां ज्ञानं प्राप्नुवाम। प्रथमं नुवुल्, यदहं पूर्वम् उक्तवान् तदेव अत्र लिखितरूपेण पठामः। एतानि वाक्यानि सावधानं परिशीलयेत। अनूप जलोटः, अनूप जलोट इति हिंदी गायकः, सः प्रसिद्धः गायकः। गायकः इत्युक्ते यः गीतं गायति सः गायकः।
कर्तृर्थे नुवुल् प्रत्ययः। रमेशः महाविद्यालये शिक्षकः, शिक्षणं करोति इति शिक्षकः, गानं करोति इति गायकः, रक्षति इति रक्षकः। एवं देवः सर्वेषाम् अपि अस्माकं रक्षकः। एतेषु वाक्येषु गायकः, शिक्षकः, रक्षकः इत्येतानि पदानि नुवुल् प्रत्ययान्तानि। धातोः कर्ता इत्यर्थे नुवुल् प्रत्ययः भवति, तस्य अक इति आदेशो भवति। नुवुल् इत्यस्य सर्वं गच्छति, अक इति तिष्ठति, नाम धातोः अन्ते अक इति पदं योजनीयं, ततः एतानि रूपाणि सिद्ध्यन्ति। तस्मात् प्रायः प्रायः इति जाग्रतो पश्यन्तु, यत्र अक इति प्रत्ययः अस्ति तत्र नुवुल् प्रत्ययान्तः, क्वचित् केवलं का इत्येव भवति। बालकः इति शब्दः अस्ति, तत्र कप् प्रत्ययः नुवुल् नास्ति, तस्य अक नुवुल् प्रत्ययान्तः शब्दः इति वक्तुं शक्यते। एतान् नुवुल् प्रत्ययान्तान् शब्दान् स्मरता। गै इति गै शब्दे इति धातुः, गायति इति गायकः। नी धातुः, नयति इति नायकः। वह इति धातुः, वहति इति वाहकः। अत्र प्रश्न अग्रेपि पश्यन्तु, एतान् पठित्वा अग्रे गच्छ। रक्षति इत्यस्य किं रूपं भवति? भवन्तः मौनं पठन्तु, यथा एतानि पदानि वयं जानीमः। रक्षति इति रक्षकः, अर्चति इति अर्चकः, पचति इति पाचकः। मौनं पठन्तु कृपया, यतः एतत् जानीमः एव, अभ्यासः नास्ति, यदस्ति तत् पठनं। क्षिपति इति क्षेपकः। क्रिकेट् क्रीडायां कन्दुकं यः क्षिपति सः क्षेपकः, विसिरेवाडु इति। तत्र वयं जावलिन् थ्रो, शार्ट् पुट् इत्यादिषु सर्वेषु एतस्य प्रयोगं कर्तुं शक्नुमः। विसिरेवाडु, यः क्षिपति सः क्षेपकः। वीक्षते, चूसेवाडु, प्रेक्षकः इति वयं वदामः, वीक्षकः इति वदामः। तत्र उपसर्गः अस्ति, अत्र उपसर्गः नास्ति, तावदेव। प्रेक्षकः इत्यत्र प्रा इति उपसर्गः, वीक्षकः इत्यत्र वि इति उपसर्गः, सः एव भेदः। धातुः समानः। गृह्णाति इति ग्राहकः, लिखति इति लेखकः, बाधते इति बाधकः, बाधपेट्टेवाडु इति। बाधपडेवाडु कादु, बाधपेट्टेवाडु। यथा अन्यस्य निंद मां బాధతే, వేరే వారి చేసినటువంటి నింద నన్ను బాధ పెడుతుంది. అత్ర నింద కర్తృపదం, నింద బాధికా అస్తి. ప్రశంసా కదాపి బాధకः न भवति, बाधिका न भवति, एवं प्रयोगः भवति. पृच्छति इति प्रच्छकः, प्राश्निकः इति प्रश्नं यः करोति सः प्राश्निकः इति अपरः शब्दः अस्ति. अडिगेवाडु, प्रश्नलु एप्पुडु अडुगुतू उंडेवाडु. पुष्णाति इति पोषकः. एतत् पदं वयं तेलुगु भाषायां वयं महाराजपोषकः, राजपोषकः इति पदं शृणुमः एव. पुष्णाति इति पोषकः. चालयति इति चालकः, पाठयति इति पाठकः. प्रापयति, अत्र प्रा इति उपसर्गः, अत्र उपसर्गसहितमस्ति, प्रापकः. परिवेशयति इति परिवेशकः, परिशीलयति इति परिशीलकः, अध्यापयति इति अध्यापकः. एतानि एव पदानि स्त्रीलिङ्गे गायिका, नायिका, वाहिका, अध्यापिका, परिवेशिका, प्रापिका एवं रूपाणि भवन्ति. अका इति स्थाने इका इति आगन्तव्यम्, एवं भेदः अस्ति. नपुंसकलिङ्गे तु अम् इति आगच्छति. पुंलिङ्गे स्त्रीलिङ्गे बहु भेदः नास्ति, अम् इति भेदः. नपुंसकलिङ्गे वाहकं, रक्षकं, ग्राहकम् एवं रूपाणि भवन्ति. एतदस्ति अस्माभिः नूल् प्रत्ययस्य पाठः अस्माकम्. अत्र कस्यापि सन्देहः अस्ति? महोदय, अत्र पाठयति प्रापयति इत्यत्र सामान्य धातुः खलु महोदय, निजन्त धातुः नास्ति खलु महोदय? न, प्राप्नोति
इति सामान्यधातुः तत् कारयति इति प्रापयति अत्र निजन्तमस्ति परिवेशयति परिशीलयति अध्यापयति एतानि त्रीणि अपि शुद्धधातवः सन्ति इति प्रापयति इत्यत्रैव निच् అన్ని చోట్ల నిచ్చే ఉంది 4 చోట్ల కూడా కానీ ప్రాపయతి అనే చోట ప్రేరణార్థంలో నిచ్చు మిగిలిన 3 చోట్ల స్వార్థే నిచ్ నిచ్ ప్రత్యయం విషయం చదువుకున్నాం చోరయతి స్వార్థే నిచ్ అస్తి అంటే నిచ్ ప్రత్యయం అక్కడే ముందర నుంచే ఉంటుంది అలాగే పరివేషయతి పరిశీలయతి అధ్యాపయతి మూడిట్లలో కూడా క్షమితం రెండే పరివేషయతి పరిశీలయతి అధ్యాపయతి అన్న చోట మూలధాతు ఏమిటి అధీతే గుర్తున్నదా ఇంగ్ ఇంగ్ అధీతేది శుద్ధధాతుः ప్రాప్నోతి ఇది శుద్ధధాతుः అత్ర నిచ్ నాస్తి పరిశీలయతి పరివేషయతి ఇత్యత్ర నిచ్ अस्ति किन्तु स्वार्थे निच् అక్కడ మూలధాతు ఉండదు ఏవం భేదः మహోదయ ప్రాపయతి అంటే ఏంటి మహోదయ బస్ యానం మాం మమ గృహం ప్రాపయతి చేరుకోవడం చేర్పిస్తుంది చేరిస్తుంది ఇత్యర్థः అహం స్వయం గృహం ప్రాప్నోమి పంచవాదనే అహం గృహం ప్రాప్నోమి ప్రతిదినం నేను స్వయం గృహాన్ని చేరుకుంటాను యానం అథవా మమ మిత్రం మాం గృహం ప్రాపయతి చేరుస్తాడు ప్రేరణార్థి అస్తి ఖలు నిచ్ తదస్తి సార్ కొన్నిట్లో ధాతువుల లోపల ఏమన్నా ఆదివృద్ధి అవుతుందా ఇప్పుడు క్షిపతి అనేది క్షేపకః అయింది లిఖతి లేఖకః అయింది ఇస్ దేర్ ఎనీ రిలేషన్ బిట్వీన్ ఆదివృద్ధి అండ్ దిస్ ధాతుస్ आदिवृद्धि वृद्धि इत्युक्ते कः आकारः एकारः वृद्धिः अस्ति वा गुणः भवति तत्र ओके यदि धातुः अकारस्य अस्ति प्रथम अक्षरम् अकारः अस्ति तर्हि तत्र दीर्घः भवति यथा क्षम्यताम् अर्चक इत्यादिषु नास्ति यत्र चालयति इत्यस्ति चालयति इत्येव भवति ధాతువులో మొదటి అక్షరము ఈ ఊ రు లు ఉన్నట్లయితే మ్యూట్ చేయండి అందరం మ్యూట్ చేయండి ప్లీజ్ ధాతువు మొదటి అక్షరములో ఈ ఊ రు లు ఉన్నట్లయితే దానికి గుణము వస్తుంది ఇది స్మర్తవ్యం క్షిప్ క్షేపకః గృ గ్రాహకః లి లేఖకః అకారము ఉంటే దాంట్లో మార్పు ఉండదు ఈ ఊరులో ఉన్నట్లయితే ఈ మార్పు వస్తుందని గుర్తుంచుకో మహోదయ పోషకః ఇత్యత్ర పోషింపబడేవాడు అనే అర్థం వస్తుందా గురుగారు పోషించేవాడు పోషక మహారాజ పోషక ఇత్యుక్తే యः పోషణం కరోతి ఇది ధన్యవాదాలు పోషింపబడేవాడు కాదు పోషింపబడేవాడంటే కర్మని ప్రయోగం అతని చేత ఇతను పోషింపబడతాడు అది కర్మని ప్రయోగం కర్మని ప్రయోగంలో నువ్వుల్ ప్రత్యయం అవ్వదు ఎందుకంటే నువ్వుల్ ప్రత్యయం యొక్క అర్థం కర్త పోషించేవాడు చూసేవాడు తినేవాడు ఏవమేవ ప్రత్యయः భవతి ఇప్పుడు త్రాయతి ధాతువు ఉంటే దానికి ఇది వస్తుందా అక్క నౌల్ ప్రత్యయం సర్వేషాం ధాతూనాం భవతి కేచన శబ్దాः ప్రసిద్ధాः భవంతి కేచన శబ్దాः అప్రసిద్ధాः భవంతి 2000 धातुभ्यः अपि एषः प्रत्ययः भवति नास्ति सन्देहः किन्तु केचन प्रत्ययाः प्रसिद्धाः भवन्ति यथा त्राता इति शब्दः तृच् प्रत्ययान्तः प्रसिद्धः अस्ति त्राति इत्यत्र रक्षिंचेवाडु किन्तु नुवुल् प्रत्ययान्तः अप्रसिद्धः अस्ति तद् द्रष्टव्यं कोशेषु द्रष्टव्यं भवति नुवुल् तृच् त्वा तुमुल् ल्यप् అనేటువంటివి తవ్యతనియర్ అనేటువంటి కృతి ప్రత్యయాలు అన్ని ధాతువులకు వస్తాయి అన్ని ధాతువులకు ఉన్నటువంటి రూపాలు కొన్ని ప్రసిద్ధంగా ఉంటాయి ప్రయోగంలో ఉంటాయి కొన్ని ప్రసిద్ధంగా ఉండవు ఎందుకంటే పర్యాయం ఆప్షన్ ఉన్నప్పుడు రెండవ దాన్ని సరళమైన దాన్ని ప్రయోగం చేసుకుంటూ వెళ్తాం అన్ని ధాతువుల్లో ప్రయోగం అనేది కనపడదు ఉండదు అని కాదు కనపడదు
త్రా రక్షणे అనేటువంటి ధాతువునకు హరిహి త్రాత ఇది ప్రసిద్ధం ఉదాహరణం. అత్ర తృచ్ ప్రత్యయः अस्ति, అక ప్రత్యయాంత రూపం అప్రసిద్ధమస్తి, నాస్తి इति न, सः भेदः अस्ति. महोदय, नुबुल् प्रत्यय तुच् प्रत्यय भावं समानं खलु? सत्यं, भावः समानः, अर्थः समानः, नास्ति सन्देहः. तृच् ऋकारान्तः भवति किन्तु कर्ता इत्येव अर्थः, नुबुल् कर्ता इत्येव अर्थः, अकारान्तः भवति, सः एव भेदः अस्ति द्वयोः. మహోదయ, ఇక వస్తే తా ప్రత్యయం అన్నారు కదా, మరి గాయిక అన్నప్పుడు అక్కడ तत्र भिन्नः प्रत्ययः. एकवारम् अहं प्रमादं कृतवान् वा, कुत्र अस्ति तद् वाक्यं? జ్ఞాపిక कुत्र अस्ति एकवारम् प्रथमपुटे प्रथमपुटे अस्ति वा? पेज् नम्बर्? पेज् नम्बर् 154 मध्ये एकवारं क्षम्यतां, ममैव भ्रमः आसीत् तस्मिन् क्षणे, एकवारं दृष्ट्वा वदामि. 154 मध्ये वाक्यमस्ति, किं वाक्यं, कुत्र अस्ति तद्? థర్డ్ పారాగ్రాఫ్ లో చివరి సెంటెన్స్ మహోదయ. థర్డ్ పారాగ్రాఫ్ కింద నుంచి థర్డ్ లాస్ట్. भाषण परिपाटी अत्रापि ज्ञापिका इत्यत्रापि नुवुल् प्रत्ययः एव अस्ति. ज्ञापकः पुंलिङ्गे, ज्ञापिका स्त्रीलिङ्गे. मम किञ्चित् अनवधानवशात् दोषः अभवत्. ज्ञापकः पुंलिङ्गे, ज्ञापिका. स्मारकः पुंलिङ्गे, स्मारिका स्त्रीलिङ्गे. स्थानद्वयेपि नुवुल् प्रत्ययः एव अस्ति. धन्यवादः. धन्यवादः, स्वागतम्. किञ्चित् पाठनसन्दर्भे अहमेव अनवधानवशात् तथा उक्तवान्, किन्तु प्रत्ययः नुवुल् प्रत्ययः एव. स्त्रीलिङ्गे इका इति आगच्छति तावत्. अस्तु, इदानीं तृच् प्रत्ययविषये पठामः. एतानि वाक्यानि सावधानं पठत. ब्रह्मा जगतः स्रष्टा, सृजति सृजतः सृजन्ति इति धातुः, निर्माता इत्यर्थः. तत्र सृज् इति धातोः तृच् प्रत्यये स्रष्टा इति रूपं भवति. शते जनेषु एकः दाता भवति, ददाति इति दाता. यः दानं करोति सः दाता, यः सृजति सः स्रष्टा. तस्मिन् कार्यक्रमे एकः एव श्रोता आसीत्, शृणोति इति श्रोता. त्रिषु अपि तृच् इति प्रत्ययः अस्ति. एतेषु वाक्येषु स्थूलाक्षरैः मुद्रितानि पदानि तृच् प्रत्ययान्तानि सन्ति. अयं प्रत्ययः अपि कर्तृर्थे एव भवति. यथा अवलोकनं कुर्वन्तु, सः दाता, तौ दातारौ, ते दातारः. सः श्रोता, तौ श्रोतारौ, ते श्रोतारः. अत्र पुंलिङ्गे ऋकारान्तस्य धातृशब्दस्य रूपाणि भवन्ति. पितृशब्दवत् न. पितृशब्दः विशेषशब्दः अस्ति. पिता पितरौ इति ह्रस्वः भवति द्विवचने, किन्तु धातृशब्दे धाता धातारौ धातारः, श्रोता श्रोतारौ श्रोतारः. पितृशब्दము విశేషశబ్దం, భ్రాతృశబ్దము పితృశబ్దము మాతృశబ్దము ఋకారాంతాల్లో విశేష శబ్దాలు. ధాత శ్రోత కర్త సామాన్య శబ్దాలు ఇవన్నీ కామన్గా ఉంటాయి. ఎందుకంటే ద్వివచనంలో హ్రస్వం ఉంటుంది. పిత పితరౌ పితరः, పితరం పితరౌ పితॄన్ इति रूपं ह्रस्वः भवति. पुंलिङ्गे ऋकारान्त धातृशब्दस्य रूपाणि, स्त्रीलिङ्गे दात्री इति रूपं भवति. नदी शब्दस्य रूपाणि दात्री दात्र्यौ दात्र्यः, नदी नद्यौ नद्यः एव. श्रोत्री श्रोत्रियौ श्रोत्रियः, कर्त्री कर्त्र्यौ कर्त्र्यः इति रूपाणि भवन्ति. नपुंसकलिङ्गे दातृ दातॄणि दातॄणि, श्रोतृ श्रोतॄणि श्रोतॄणि, कर्तृ कर्तॄणि कर्तॄणि इति प्रथमा विभक्ति द्वितीया विभक्ति च रूपम् एवमेव भवति.
तृतीया विभक्तिता धातृशब्दवस् धात्रा धातृभ्यां धातृभिः श्रोत्रा श्रोतृभ्यां श्रोतृभिः एवं रूपाणि भवन्ति। स्पष्टमस्ति? अत्र प्रश्नः अस्ति वा कस्यापि? अग्रे अन्यानि उदाहरणानि पश्यामः। మహోదయ ఒక డౌట్ మహోదయ, ఇక్కడ మనము ఇది చెప్పారు కదా, చాలకః పాఠకః ప్రాపకః ఇలాగ చెప్పినప్పుడు ఇక్కడ ఇది ఉపపద సమాసం ఏమన్నా వస్తుందా మహోదయ? నాకు తెలియక అడుగుతున్నా. समासः नास्ति तत्र, सामान्यः प्रत्ययः एव अस्ति। उपसर्गयोगे आचरति इति आचार्यः इत्यादिषु अस्ति, सः भिन्नः विषयः, अत्र तद् नास्ति। నమస్తే గురుగారు, కొంచెం ఈ రుకారాంత శబ్దాలు చెప్పరా? భ్రాత, మాతృ శబ్దము, మాత, పిత ఈ మూడు శబ్దాలు విశేష శబ్దాలు. ఎందుకనంటే ద్వివచనంలో వీటికి హ్రస్వం వస్తుంది. మిగతా రుకారాంత శబ్దాలన్నీ సామాన్య శబ్దాలు, అన్నింటి రూపాలు సమానంగా ఉంటాయి. పితృశబ్దం, భ్రాతృశబ్దం, మాతృశబ్దం ఈ మూడు సమానంగా ఉంటాయి, సామాన్య రుకారాంత శబ్దం కన్నా వేరుగా ఉంటాయి. ఇది తాత్పర్యం. అగ్రే ధన్యవాదాలు. ప్రశ్నः अस्ति वा? हरि ओम्. మీ సందేహం తీరిందా? మహోదయ సందేహः नास्ति. सम्यक्, उत्तमम्. इदानीं तृच् प्रत्ययान्तशब्दानाम् उदाहरणानि एतान् अपि स्मरत। शृणोति इति श्रोता, करोति इति कर्ता, गच्छति इति गन्ता, पठति इति पठिता। नुवुल् मध्ये पाठकः इति भवति, अत्र पठति इति भवति। पृच्छति इति प्रष्टा इति रूपं भवति, किञ्चित् विशेषरूपं जागृते पश्यन्ति। तथा सृजति स्रष्टा, पृच्छति प्रष्टा, ददाति दाता, भुङ्क्ते भोक्ता, धरति धर्ता, गायति गाता, स्तौति स्तोता, हन्ति हन्ता, लभते लब्धा, లబ్ధా, లబ్ధారౌ, లబ్ధారః. ఈ లబ్ధ అనేటువంటి రూపం రెండు చోట్ల కనబడుతుంది. తప్రత్యయంలో కూడా లబ్ధం అనే ఉంటుంది, స్త్రీలింగంలో లబ్ధా. కానీ లబ్ధా, లబ్ధారౌ, లబ్ధారః అని కూడా ఉంది. సో వాక్యంలో ఏకవచనంలో కర్తృర్థంలో ఉంటే లబ్ధా, లబ్ధారౌ, లబ్ధారః అని తీసుకోవాలి. మయా పుస్తకం లబ్ధం అనే అర్థంలో అయా లేదు, మయా లేఖని లబ్ధా అన్న చోట లేఖనికి విశేషణంగా తీసుకొని మనం వాక్యాన్ని అర్థం చేసుకోవాలి. అధీతే యః పఠతి, యః అధ్యయనం కరోతి సహ అధ్యేత, అధ్యాపనం కరోతి అధ్యాపయిత, మధ్య భేదः अस्ति. అధ్యాపకः, అధ్యాపయిత శిక్షకుడు అనే అర్థంలో. అధ్యేత ఇది తృచ్ ప్రత్యయः. విక్రేత తెలుగు శబ్దం తు अस्ति, తెలుగు పదమపి अस्ति तद् విక్రేత. స్మర్త, చేత, చేతస్ అనే సకారాంత శబ్దము మనస్సును తెలియచేస్తుంది, అది వేరు. చినోతి అన్నీ దగ్గర చేసేవాడు, అంటే అన్ని కలెక్ట్ చేసేవాడిని చేత అని కూడా అనొచ్చు, అథవా సెలెక్ట్ చేసేవాడిని చేత అని అనొచ్చు. ప్రవిశతి ప్రవేష్ట, దధాతి ధాత అంటే భరించేవాడు, పోషించేవాడు అని అర్థం. దుధాయ్ ధారణ పోషణయో, భర్త అనొచ్చు, లేదు బ్రహ్మ అనొచ్చు, దేవ ఇత్యపి వక్తుం శక్నుమः వయం. ధాత इति. जानाति इति ज्ञाता. स्पष्टमस्ति तावत्पर्यन्तं? प्रश्नः अस्ति कस्यापि? మహోదయ స్తౌతి అంటే ఏంటి మహోదయ? స్తౌతి స్తుతించడం, స్తుతి చేయడము. ధన్యవాదాలు మహోదయ. స్తుతి చేసేవాడు. స్తోత్రం అని తెలుగులో ఉంది కదా, స్తుతి చేసేటువంటి ఏదైతే శ్లోకాలు ఉన్నాయో దాన్ని స్తోత్రం అంటాం. అక్కడ అన్ని చోట్ల కూడా ధాతువు ఒకటే. వదతు భగిని.
లబ్ధ అనే ఉంది కదండి, అది స్త్రీలింగంలో ఎలా రాయాలి మహోదయ? లబ్ధ్రీ వీటన్నింటినీ కూడా ఈకారాంతమే. ధాత్రి, క్షేత్రి, స్మర్త్రి, కర్త్రి, గాత్రి ఏమేవ రూపాన్ని సర్వత్ర రూపం సమానం. లబ్ధ్రీ ఇది భవతి. ధన్యవాదాలు. अस्तु, अन्यदेकं षोडशपाठस्य प्रथमः अभ्यासः अस्ति कश्चन. तम् अभ्यासं भवन्तः कर्तुं शक्नुवन्ति. यतः सरलः अभ्यासः अस्ति. अहम् अग्रे गच्छामि वा अत्रैव अभ्यासं कुर्मः वा? గురువుగారు ఒక నిమిషం క్షమితాం. ఇప్పుడు ఇవన్నీ లకార రీత్యా తీసుకుంటే ఇది లుట్ లకారం ఏకవచనం కదా గురువు గారు? లుట్ లకారమా? ఏం లకారం అంటే కొత్తగా చెప్తున్నారు మీరు? ఇప్పుడు లకారము లట్ కాదు గురువు గారు, భవిత అని వస్తుంది కదా. రూపంలో అలా అనిపించినా కూడా అర్థము వేరు. భవిత జరగబడుచున్నది, గంత వెళ్ళబడుతాడు. ఏవం అర్థः अस्ति भिन्नः अर्थः. रूपं समानतया दृश्यते, किन्तु एतद् तृच् प्रत्ययान्तं कर्तारं बोधयति. ఇప్పుడు దీనికి బహువచనం ఉండదా మా గురువు గారు? శ్రోత్రి इदानीं श्रोता 156 पेज् पश्यतु. 156 अन्तिम 1 and 2 पायिण्ट् पश्यतु. दाता दातारौ दातारः. సారీ సారీ గురువు గారు, క్షమ్యతాం. दाता दातारौ दातारः दातारं दातारौ दातॄन् दात्रा दातृभ्यां दातृभिः इति सप्तविभक्तिषु रूपं भवति. दात्री दात्र्यौ दात्र्यः दात्रीं दात्र्यौ दात्रीः दात्र्या दातृभ्यां दातृभिः दात्र्यै दातृभ्यां दातृभ्यः दात्र्याः दातृभ्यां दातृभ्यः एवं सप्तरूपाणि भवन्ति. नदीवरूपाणि सप्तविभक्तिषु रूपं भवति एतस्य. अस्तु महोदय, क्षम्यतां, टैं తీసుకున్నాం. इदानीं षोडशपाठस्य प्रथमः अभ्यासः अस्ति रिक्तस्थानानि पूरयत. उदाहरणं वदामि. अध्यापिका अध्यापिके अध्यापिकाः. अध्यापिकाः इति पदमस्ति. एकवचन द्विवचनरूपाणि पूरणीयानि. अध्यापिका अध्यापिके अध्यापिकाः. पोषकः पोषकौ पोषकाः. वक्ता वक्तारौ वक्तारः. एवं क्रमशः अत्र 12 बिन्दवः सन्ति. एतत् किञ्चित् वयं कुर्मः. एवं संयोजयत इत्यपि अस्ति. देवता रक्षिका स्त्रीलिङ्गं. यानानि गन्त्रूणि गन्तृ गन्तॄणि गन्तॄणि. रामः ज्ञाता. रामः अस्माकं सर्वेषामपि ज्ञाता, मనందరిని తెలిసినవాడు రామः. ज्ञाता. महिले पठित्रौ पठित्र्यौ पठित्र्यौ पठित्री पठित्र्यौ पठित्र्यः. अग्रे गीता नायिका नायिका छात्रौ द्विवचनं पठितारौ पठितारौ. ज्येष्ठः परिशीलकः परिशीलकः ताः స్తోత్రయः స్తోత్రయः. స్తోత అంటే స్తోత్రము చేసేవాడు, అంటే ప్రార్థనాదులు చేసేవాడు. స్తోత్రియ అంటే మహిళ. మహిళా సమాజే స్తోత్రాదికం కుర్వంతి గృహే తాः స్తోత్రియः इत्यर्थः. नदी नद्यौ नद्यः इव. स्तोत्री स्तोत्र्यौ स्तोत्र्यः. अत्र तृतीयः अभ्यासः अस्ति. धातुः अस्ति, प्रत्ययः अस्ति. तयोः द्वयोः योजनं कृत्वा अस्माभिः पदं पूरणीयमस्ति. तत्र एकः एव अस्ति. नुवुल् इत्युक्ते अक. स्मरन्तु, नुवुल् इत्युक्ते अक. लेखकः अस्ति. तत्र एकः एव लेखकः अस्ति. द्वितीयं वाक्यं वदन्तु. नलभीमौ प्रसिद्धौ पाचकः पाचकौ द्विवचनं. नलभीमौ
प्रसिद्धौ पाचकौ। तृतीयं वाक्यं महाविद्यालये बालिकाः बह्व्यः सन्ति। पठित्र्यः पठित्री एकवचने, बालिकाः बहुवचने इति कृत्वा पठित्र्यः बालिकाः इति वाक्यं वक्तव्यं। महाविद्यालये पठित्र्यः बालिकाः बह्व्यः सन्ति। संस्कृतस्य वर्धने बाधकाः बाधिकाः इति महोदय। समस्याः इति स्त्रीलिङ्गे, बाधिकाः बाधिकाः इति वक्तव्यं, न तु बाधकाः। बाधकाः इत्युक्ते पुंलिङ्गे वक्तव्यं। समस्याशब्दः स्त्रीलिङ्गे, संस्कृतस्य संवर्धने बाधिकाः समस्याः अस्माभिः परिहर्तव्याः इति वाक्यं। बृहद्यानानि कदाचित् प्राणानां अपहृतानि अपहरकाणि महोदय। पुंलिङ्गे हारकम् अपहारकाणि भवन्ति। बृहद्यानानि कदाचित् प्राणानाम् अपहारकाणि भवन्ति इति वाक्यं। बहवः राष्ट्रहितं न चिन्तयन्ति। बहवः नेतारः राष्ट्रहितं न चिन्तयन्ति। आवां सर्वदा अन्यैः कृतस्य उपकारस्य स्मर्तारौ आवां खलु आवां सर्वदा अन्यैः कृतस्य उपकारस्य स्मर्तारौ भवावः। सर्वदा स्मరించుకునే వాళ్ళము అవుదాము इति वाक्यस्य भावः। अष्टमवाक्यं नृत्यकार्यक्रमे द्वे बाले एव वीक्षिके वीक्षकौ न भवति खलु, बाले बाले स्त्रीलिङ्गे वीक्षिके आस्ताम् इति। नवमं वाक्यं माता पितरौ एव शिशोः उत्तमौ पालकौ। यत्र पुंलिङ्ग स्त्रीलिङ्ग शब्दयोः द्वयोः अपि प्रयोगः भवति तत्र पुंलिङ्गे प्रयोगः शक्यते। पालकौ माता पितरौ एव शिशोः उत्तमौ पालकौ स्तः भवतः। दशमं वाक्यं कृपया वाक्यकथनानन्तरं म्यूट् कुर्वन्तु, न विस्मरन्तु। अग्रिमं दशमं वाक्यं मम द्वे पुत्र्यौ अपि संस्कृतस्य अध्येतारौ पुल्लिङ्गे, अत्र अध्येत्र्यौ यथा पुत्र्यौ तथा अध्येत्र्यौ इति वक्तव्यम्। अध्येत्र्यौ स्तः। एकादशवाक्यं समाजस्य उद्धर्तारः धाता धातारौ धातारः अस्ति खलु, उद्धातारः इति वक्तव्यं। क्षम्यतां, द्रुधातोः रूपं किं? धाता धातारौ धातारः। उत् इति योजयन्तु। समाजस्य उद्धातारः जनमानसे सर्वदा निवसन्ति। समाजोद्धारकाः इति वयं वदामः खलु, समाजस्य उद्धरणं ये कुर्वन्ति ते। तर्हि रूपं किम्? उद्धातारः। पुनः वदन्नस्मि, उद्धातारः जनमानसे सर्वदापि निवसन्ति। 12 उदाहरणम् अप्रियस्य च पथ्यस्य वक्ता श्रोता च वक्ता श्रोता च दुर्लभः। అంటే మనకి డైజెస్ట్ కానిటువంటి వాక్యాన్ని లోకల్లో చెప్పేవాడు వినేవాడు కూడా దుర్లభం. ఏదైనా ఒక వాక్యం చెప్పినప్పుడు మనకి అది తీసుకోలేమనుకోండి,
అంటే ఎదుటివాడు ఈ మాట నేను చెప్తే అర్థం చేసుకుంటాడో చేసుకోలేడో అనేటువంటి చెప్పేటువంటి వ్యక్తి లోకల్లో దుర్లభం. ఆ మాటను విని అర్థం చేసుకునేటువంటి వ్యక్తి కూడా దుర్లభంగా ఉంటారు. ఇది వాక్యం, ఇది ప్రసిద్ధం వాక్యం. అప్రియస్య, ప్రియం కానటువంటి పథ్యం ఏదైతే ఉందో దాన్ని చెప్పేవాడు వినేవాడు కూడా దుర్లభుడు. అస్తు ఇదాनीम् अग्रे अस्ति षोडशपाठस्य महोदय आं वदतु. 11th वन చెప్పండి మహోదయ. ఏకాదశం సమాజస్య అది ఒకసారి मुक्तं पुनः वदन्नस्मि. समाजस्य उद्धातारः, क्षम्यतां, धाता इति धातुशब्दे धातुः कः अस्ति? धा धातुः, न तु ध्रुव. भ्रमः ममेव भवति. एकवारं भवती प्रत्युत्तरं वदति, ममेव प्रतिध्वनिः आगच्छति. कृपया म्यूट् करोतु, अन्यथा न स्वीकरोतु. धाता इत्यत्र धा धातुः, अत्र दत्तमस्ति धृ धातुः. अतः उद्धर्ता ఏకవచనే. పునః వదనస్మి, ఉద్ధర్త, ఉద్ధరించేటువంటి వాడు, సమాజాన్ని ఉద్ధరించేవారు ఇది వాక్యం. తర్హి బహువచనే ఉద్ధర్తారః, పైన కూడా రేప ఉంటుంది. ధాతారః అన్న చోట పైన రేప ఉండదు, చివరిలో రేప ఉంటుంది. అతः సమాజస్య ఉద్ధర్తారः ఇది పదం. కారణం धाता धातारौ धातारः इत्यत्र धा धातुः, अत्र धृ धातुः. तस्य रूपाणि वदामि. धर्ता धर्तारौ धर्तारः इति रूपं. धारयिता धारयितारौ धारयिताः అనేటువంటి రెండు ధాతువులు ఉన్నాయి, రెండు శుద్ధమే. ఉద్ధర్తారः अथवा उद्धारयितारः रूपद्वयमपि शुद्धं. एकत्र निच् अस्ति, एकत्र निच् नास्ति. स्वार्थे निच् अंटां दान्नि. सो उद्धर्तारः जनमानसे तिष्ठन्ति, उद्धारयितारः जनमानसे तिष्ठन्ति. रूपद्वयमपि शुद्धमस्ति. धातुद्वयं రెండు వేరు వేరు ధాతువులు, ఒకటి నిజంత ధాతువు, ఒకటి కేవల ధాతువు. ఉద్ధర్తారः అథవా ఉద్ధారయితారः. స్పష్టం వా ఇదాनीं? మహోదయ ధన్యవాదాలు. నేను ఇందాక ధాతువు తీసుకొని ధాతారవ్ అన్నాను. ధాతారవ్ అనేటువంటిది ఇక్కడ రాదు, ధాతువు ఎక్కడైతే ఉందో అక్కడ వస్తుంది. इतः परं षोडश अभ्यासस्य पाठस्य चतुर्थः अभ्यासः अस्ति. एतेषु श्लोकेषु विद्यमानानि नुवुल् तृच् शब्दान् पृथक् लिखता. जनिता चोपनेता च यश्च विद्यां प्रयच्छति, अन्नदाता भयत्राता पंचैते पितरस्मृताः. जनिता जन्म यः दत्तवान् सः जनिता. उपनेता उपनयनं यः कृतवान् गुरुः सः. अन्नदाता अन्नं यः दत्तवान् सः. भयत्राता भयात् यः रक्षणं करोति सः. विद्यां प्रयच्छति विद्यादाता, तत्र तृच् नास्ति किन्तु भावः सः, यः विद्यां ददाति. एते पञ्चजनाः अस्माकं पितरः सन्ति. के? जनिता जन्मदाता, उपनेता, विद्यादाता, अन्नदाता. एते पञ्चजना. भयत्राता पञ्चजनाः अस्माकं पितृसदृशाः इति वक्तव्यं. केवलं यः जन्म दत्तवान् सः एव नास्ति, अन्य सर्वेपि अस्माकं पितृसमानाः इति प्रसिद्धम्. अत्र तृच् प्रत्ययान्तानि पदानि कानि सन्ति? 4 सन्ति. वदन्तु. जानीता जनिता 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 उपनेता अन्नदाता भयत्राता. एतानि सर्वाणि तृच् पदान्तानि सन्ति. कर्ता कारयिता चैव प्रेरकश्च अनुमोदकः. सुकृते दुष्कृते चैव चत्वारः सहभागिनः. यद्वयं पापं कुर्मः पुण्यं कुर्मः तस्य भागं चत्वारः 25% प्राप्नुवन्ति. के ते? स्वयं यः करोति कर्ता. तत्र कः प्रत्ययः अस्ति? तृच्. कारयिता यः अस्माभिः तत् कार्यं कारयति, प्रेरकः. अत्र कः प्रत्ययः अस्ति?
లిచ్ తృచ్చేవ నిచ్ అస్తి తృచ్చేవ అస్తి. తృచ్ ఇక్కడ రెండు. మనకి పాఠంలో తృచ్చ నువ్వుల రెండే చూడాలి. కారయిత అన్న చోట నిచ్చి ఉన్నప్పటికీ కూడా చివరి ప్రత్యయం ఏది? తృచ్ ప్రత్యయం. సో కర్త కారయత ఇత్యత్ర స్థానద్వయపి తృచ్ ప్రత్యయ. ప్రేరయతి ఇది ప్రేరక, అనుమోదయతి ఇది అనుమోద. ప్రేరయతి अस्मान् उत्तमं, भवन्तः एतत् कार्यं कुर्वन्तु, मम भवतां पृष्ठतः प्रेरणा अस्ति इति वदन्ति. प्रेरकः. अन्तिमः अस्ति अनुमोदकः. अस्तु क्यारि आन् इति యాక్సెప్టెన్సీ దదాతి, సహ అనుమోదయతి ఇది అనుమోదక. అంటే వాడు ప్రేరేపించడు, కానీ మనం చేస్తున్నటువంటి పుణ్యపాప కర్మలను చూస్తూ చెయ్యండి అనేటువంటి భావాన్ని యాక్సెప్ట్ చేస్తాడు. అది పుణ్యమా, దానిలో పుణ్యభాగం వస్తుంది. అది పాపమైనప్పటికీ కూడా ఆపకుండా ఎవరైతే దాన్ని యాక్సెప్ట్ చేస్తాడో ఆ పాపంలో అతనికి కూడా భాగం. అంటే మనం పాపం జరుగుతున్నప్పుడు చేయకూడదు, చేయించకూడదు, చేయడానికి ప్రేరేపించకూడదు, చేస్తున్న దాన్ని చూసి ఆపకుండా ఉండకూడదు. అప్పుడు కూడా మనకి పాపంలో భాగం వస్తుంది, పుణ్యంలో అయినా భాగం వస్తుంది. పుణ్య పని చేస్తున్నాడు, అతన్ని చూస్తూ యాక్సెప్టెన్స్ చేసామనుకోండి, అతను చేసిన పుణ్యఫలంలో మనకి భాగం వస్తుంది. కర్త కారయిత చైవ ప్రేరకశ్చ అనుమోదక. సుకృతే దుష్కృతే చైవ పుణ్యకర్మ పాపకర్మ స్థానద్వయేపి చత్వారः अपि समाभागिनः. तर्हि अत्र तृच् प्रत्ययान्तपदानि कानि? कर्ता कारयिता द्वयमेव. नूलन्तपदानि कानि? ప్రేరకః అనుమోదకః. ప్రేరేపించేవాడు, అనుమతినిచ్చేవాడు. మహాభాగినః కూడా అవుతుందా మహోదయ? సమానం భాగం యస్య సహ సహభాగినః ఇది నిని ఇది ప్రత్యయः అస్తి. కలది కలవాడు, గుణము కలవాడు గుణి, జ్ఞానము కలవాడు జ్ఞాని. తత్ర నిని అనేటువంటి ప్రత్యయం ఉంది. ఇన్ అనే ప్రత్యయం సహ అత్ర నాస్తి. గుణి, జ్ఞాని, దోషి అత్ర సర్వత్రాపి ఇని ఇది ప్రత్యయం. ఇని అంటే మూలం నిని, అందులో మిగిలే ఇన్ అనేటువంటి ప్రత్యయం. నకారాంత ప్రతిశబ్దः సహ. అగ్రే తారకో యాతుధానానాం తారకో భవవారథేః పాలకో జీవజాతస్య నాయకో జేతాద్ధరిః. इतः आरभ्य वयम् अग्रे श्वः नास्ति शनिवासरे अस्माकं पुनः कक्षा भविष्यति. एतद् भवन्तः कृत्वा आगच्छन्ति चेत् मम किञ्चित् समयः रक्षितः भवति. यत्र सन्देहः अस्ति तस्मिन् विषये वयं पठामः. इतः आरभ्य भवन्तः यावत् कर्तुं शक्नुवन्ति तावत् कुर्वन्तु. वयं किञ्चित् वेगेन पाठं पठिष्यामः. अद्य वस्तुतः अहं प्रश्नपत्रविषये वदामि इति चिन्तितवान्. शनिवासरे षोडशपाठं समाप्य प्रश्नपत्रविषये वयं चर्चां करिष्यामः. अस्तु महोदय, प्रसादराव महोदय वदतु. पूर्वतनपाठे यत् श्लोकः आसीत् नमस्तङ्गशिरश्च विषये, तदपि अहं नोक्तवान् खलु. तस्य किं भावार्थः वक्तव्यः खलु. विग्रहवाक्यमेव ईप्सितं. विग्रहवाक्यं वक्तव्यं तदपि अहं विग्रहवाक्यानि पञ्चवाक्यानि तत्र भवितुम् अर्हन्ति. ते के? पञ्चसमासाः भवन्ति. तेषां विग्रहवाक्यकथनम् अहं वदिष्यामि अग्रिमसप्ताहे. आम्, धन्यवादः. भवतु. तर्हि इदानीं शान्तिमन्त्रेण अद्यतनकक्षाम् अत्र वयं समापयामः. अहम् एकां सूचनां करोमि ग्रूप् मध्ये. इदानीं 7मे दिनाङ्के परीक्षां के लिखन्ति ते स्वस्य नाम दूरवाणीसङ्ख्यां च मह्यं प्रयच्छन्तु. तत्र लिखन्तु. नाम नूतनाः परीक्षां न लेखिष्यन्ति, तत् स्पष्टमस्ति. प्राचीनेषु अपि ये लिखन्ति अहं सूचनां करोमि रात्रौ, ततः परं भवन्तः तत्र लिखन्तु. नाम कति जनाः परीक्षां लिखन्ति इति अस्माकं योजनादृष्ट्या अपेक्षितं भवति, तदनुसारम्. अस्तु. सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्.
ఓం శాంతి శాంతి శాంతి. శుభరాత్రి. ధన్యవాదాలు. ధన్యవాదాలు మహోదయ. अद्य बहु वेगेन गतं महोदय कक्षा. अस्तु, अग्रिमकक्षां ధన్యవాదాः మహోదయ. ఒకటి రాసుకునే లోపల ఒకటి వెళ్ళిపోతున్నారు మహోదయ. ఈరోజు చాలా ఫాస్ట్ అయింది మహోదయ. वदन्ति चेत् अहं किञ्चित् मन्दं करोमि. आहत्य प्रतिवन्तः, किन्तु अहम् अधिकम् उक्तवान्, तद् लेखितुं समयः अपर्याप्तः. आं महोदय. अस्तु ధన్యవాదాలు మహోదయ. पश्यन्तु भवन्तः, तत्र आगच्छति सर्वं लेखितुं अधिकतया उक्तवान् महोदय. अधिकविषयान् उक्तवान् समापयामि इति अस्ति मम पाठ्यक्रमः. अग्रे भवन्तः 7 दिनानि समयं प्राप्नुवन्ति, तदस्ति मम चिन्ता. చాలా మంచి మంచి విషయాలు చెప్పారు గురుగారు ఈ రోజు. కానీ రాసుకోవడమే కాలేదు గురుగారు, ఫాస్ట్ అయిపోయింది. अपलोड करोमि इदानीं. ధన్యవాదాలు.